स्वमह्यं तन्न प्रजां वीरवदेगो जनोतो गोभिर्नाश्वै समरक्तो यज्ञं वायुर्नक्षत्रमभ्येति निष्ट्यां तिग्मजुङ्गो वृषभो रुरुवाणः समीरयन् भुवनामातरिष्वा अपद्वेषागुंसिनुदता मगादीः तन्नो वायुस्त्वधुनिष्ट्या शृणोतु तन्नक्षत्रम् भूहृदास्त्वमह्यम् तन्नो देवासो अनुजानन्तु कामम् यथा तने मधुरितानि विश्वा दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवानुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नि विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशोचशत्रोरपबाधमानौ अपक्षुधन्नुदतामरातिम् पूर्णा पश्चादुतपूर्णा पुरस्तात् उन्मध्यतः पूर्णमासीजिगाया तस्यां देवाधिसंवसन्तः उत्तमे नाग इहमादयन्तः पृथ्वी सुवर्चायुमतिः सजोषाः पौर्णमास्युतगाच्छोभमाना आप्याययन् देवहितानि विश्वाहायजमानाय यज्ञम् ऋद्ध्यास्महव्यैर्नमसोपसद्य मित्रम् देवम् मित्रधेयम् नास्तु अनुराधाहविषामर्थयन्तः शतञ्जे वेम शरदः सवीराः चित्रम् नक्षत्रमुदगात् पुरस्तात् अनुहरिजिगद्वदन्ते तन्मित्रयेति बधिभिर्देवयानैः हिरण्ययैर्विदधैरन्तरिक्षे इन्द्रो ज्येष्ठामनक्षत्रमेति यस्मिन् वृत्रम् वृत्रतोर्ये ततार तस्मिन् वयममृतम् गुहानाः क्षुभन्तरे मधुरिन्दुरिष्टिम् पुरन्दराय वृषभाय धृष्णवे अषाढाय सहमानाय मेधुषे इन्द्राय ज्येष्ठा मधुमग्गुहाना ृणोतु यजमानाय लोकम् मूलम् प्रजाम् वीरवतीम् विदेय पराच्छेदुनिर्हृदिः परा च गाभिर्नक्षत्रम् पशुभिः समक्तम् अहर्भूयात् यजमानाय मह्यम् अहर्णो अद्यसुमिते दधातु मूलम् नक्षत्रमिति यद्वदन्ति पराजीम् वाचानिर्मितिम् नुदामि शिवम् प्रजायै शिवमस्त्वमह्यम् विभिन्नेत्पापयस्वतीम् देवानाम् धेनुगो सुदुःखामनपः स्फुरन्ति
इन्द्रस्वामं पिबतु क्षेमास्तु नः श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीवटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। Thank you.
जी।
ಕ್ಷಮಿ
ನಮನ ಸಲ್ಲಿಸಿ ಸಲಹುವ ಎಲ್ಲ ಭಕ್ತರ ಮನ ಸಲ್ಲಿಸಿ ಸಲಹುವ ಎಲ್ಲ ಭಕ್ತರ ಮನ ಸಲ್ಲಿಸಿ ಸಲಹುವ ಮಲ್ಲಿನ ಕಬುರದ ಚಲ್ವಾ ಶ್ರೀ ಕೃಷ್ಣನ ದಾಸನೆ ನಿಜೋ ನಿನ್ನ ಶ್ರೀನಿವಾಸ ಕ್ಷಮಿಸೋ ಎಲ್ಲ ಶ್ರೀನಿವಾಸ ಕ್ಷಮಿಸೋ ಎಲ್ಲ.